ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇವತ್ತು ಚಾತುರ್ಮಾಸದ ಮೊದಲ ಏಕಾದಶಿ. ಈ ಏಕಾದಶಿಯ ಹೆಸರು ಕಾಮಿಕ ಏಕಾದಶಿ. ಈ ಏಕಾದಶಿಯ ದಿನ ಎರಡು ಶಕ್ತಿಶಾಲಿ ಯೋಗಗಳಾದ ವೃದ್ಧಿಯೋಗ ಹಾಗೂ ಧ್ರುವಯೋಗಗಳು ಕೂಡ ಒಟ್ಟಿಗೆ ಬಂದಿವೆ. ಹಾಗಾಗಿ ಈ ಶಕ್ತಿಶಾಲಿ ಏಕಾದಶಿಯಂದು ನಾವು ಶ್ರೀ ವಿಷ್ಣು ಸಹಸ್ರನಾಮದ ಮೂರು ಸಾಲಿನ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಬೆಳಿಗ್ಗೆ 108 ಬಾರಿ, ಮಧ್ಯಾಹ್ನ 108 ಬಾರಿ, ಸಂಜೆ 108 ಬಾರಿ ಹಾಗೂ ನಾಳೆ ಬೆಳಿಗ್ಗೆ ಪಾರಣ ಸಮಯದಲ್ಲಿ 108 ಬಾರಿ ಭಕ್ತಿ ಮತ್ತು ವಿಶ್ವಾಸದಿಂದ ಕೇಳಿದ್ರೆ ಕಾಮಿತ ಫಲಗಳು ಅತಿ ಶೀಘ್ರದಲ್ಲಿ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತವೆ. ಅಂದರೆ ಸಕಲ ಮನೋಕಾಮನೆಗಳು ಅತಿ ಶೀಘ್ರದಲ್ಲಿ ಈಡೇರ್ತವೆ ಎಂದು. ಪಾಪಕರ್ಮಗಳು ಕ್ಷಣದಲ್ಲಿ ಭಸ್ಮವಾಗಿ ಹೋಗ್ತವೆ. ಶ್ರೀ ಲಕ್ಷ್ಮೀನಾರಾಯಣ ದೇವರ ಆಶೀರ್ವಾದ ಸಿಗ್ತದೆ. ಕಷ್ಟ ಕಾರ್ಪಣ್ಯಗಳು ದೂರವಾಗ್ತವೆ. ಅಪಾರ ಪುಣ್ಯ ಫಲ ಸಿಗ್ತದೆ. ಎಷ್ಟು ಪುಣ್ಯ ಫಲ ಸಿಗ್ತದೆ ಅಂದ್ರೆ, ಒಂದು ಅಶ್ವಮೇಧ ಯಜ್ಞ ಮಾಡಿದಷ್ಟು ಪುಣ್ಯ ಫಲ ಸಿಗ್ತದೆ. ಅಶ್ವಮೇಧ ಯಜ್ಞದಲ್ಲಿ ಸಾವಿರಾರು ಸಾಧು ಸಂತರಿಗೆ, ಬ್ರಾಹ್ಮಣರಿಗೆ ಹಾಗೂ ಪ್ರಜೆಗಳಿಗೆ ಭೋಜನ ಇತ್ಯಾದಿಗಳನ್ನು ದಾನ ಮಾಡ್ತಾರೆ. ಅಷ್ಟೊಂದು ದಾನ ಮಾಡಿದ ಫಲ ನಮಗೆ ಇವತ್ತು ಈ ಏಕಾದಶಿ ವ್ರತಾಚರಣೆ ಮಾಡಿ ಈ ಮಂತ್ರವನ್ನು ಕೇಳಿದ್ರೆ ಸಿಗ್ತದೆ. ವ್ರತಾಚರಣೆ ಮಾಡ್ಲಿಕ್ಕಾಗದಿದ್ರು ಇವತ್ತು ಶ್ರೀ ಲಕ್ಷ್ಮೀನಾರಾಯಣ ದೇವರ ಪೂಜೆ ಮಾಡಿ ಈ ಮಂತ್ರವನ್ನು ಕೇಳಿದ್ರೆ ಅಪಾರ ಪುಣ್ಯ ಫಲ ಸಿಗ್ತದೆ ಮತ್ತು ಸುಖ ಸಮೃದ್ಧ ಜೀವನ ದೊರೆಯುತ್ತದೆ. ವೃದ್ಧಿಯೋಗದಿಂದ ಅಭಿವೃದ್ಧಿ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ ಮತ್ತು ಧ್ರುವಯೋಗದಿಂದ ಸ್ಮರಣೆ ಶಕ್ತಿ, ವಿದ್ಯೆ, ಬುದ್ಧಿ, ತಾಳ್ಮೆ ಹಾಗೂ ಜೀವನದಲ್ಲಿ ಸ್ಥಿರತೆ ದೊರೆಯುತ್ತದೆ. ಇವತ್ತು ಸಹಾಯದ ಅವಶ್ಯಕತೆ ಇರುವವರಿಗೆ ಅನ್ನದಾನ ಮಾಡಿ. ಹೀಗೆ ಮಾಡುವುದ್ರಿಂದ ಪಾಪನಾಶವಾಗ್ತದೆ ಮತ್ತು ಪುಣ್ಯ ಫಲ ದೊರೆಯುತ್ತದೆ. ಕಾಮಿತ ಫಲಗಳು ತುಂಬಾ ಬೇಗ ದೊರೆಯಬೇಕೆಂದರೆ ಇವತ್ತು ಶ್ರೀ ಲಕ್ಷ್ಮೀನಾರಾಯಣ ದೇವರಿಗೆ ಕೇಸರಿ ಹಾಕಿದ ಹಾಲನ್ನು ನೈವೇದ್ಯವಾಗಿ ಅರ್ಪಿಸಿ. ಈ ನೈವೇದ್ಯ ಅರ್ಪಿಸುವುದರಿಂದ ಶ್ರೀ ಲಕ್ಷ್ಮೀನಾರಾಯಣ ದೇವರು ನಮ್ಮ ಮೇಲೆ ತುಂಬಾ ಬೇಗ ಪ್ರಸನ್ನರಾಗ್ತಾರೆ ಮತ್ತು ಕಾಮಿತ ಫಲಗಳನ್ನು ಕೂಡ ತುಂಬಾ ಬೇಗ ಕೊಡ್ತಾರೆ. ಜೊತೆಗೆ ಶ್ರೀ ಲಕ್ಷ್ಮೀನಾರಾಯಣ ದೇವರ ಆಶೀರ್ವಾದ ಸದಾ ನಮ್ಮ ಮೇಲೆಯೇ ಇರ್ತದೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ನಾಳೆ ಯಾವ ತಿಥಿ ಇದೆ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಸಿ, ಏಕಾದಶಿ ತಿಥಿ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಸದಾನಂದ್ ನಾಯಕ್. ಸದಾನಂದ್ ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡ್ವ. ಕಾಮಿಕ ಏಕಾದಶಿಯ ಇನ್ನೊಂದು ಹೆಸರೇನು? ಎ ಪುಣ್ಯ ಏಕಾದಶಿ, ಬಿ ಪವಿತ್ರ ಏಕಾದಶಿ, ಸಿ ವೃದ್ಧಿ ಏಕಾದಶಿ, ಡಿ ದಧಿ ಏಕಾದಶಿ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಕಾಮಿಕ ಏಕಾದಶಿ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ಲಕ್ಷ್ಮೀನಾರಾಯಣಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನಿಮಗೆ ನಿಮ್ಮ ಜೀವನದಲ್ಲಿ ಏನೇ ತೊಂದರೆ ಇದ್ದರೂ ಶ್ರೀ ಗುರು ರಾಘವೇಂದ್ರ ಜ್ಯೋತಿಷ್ಯಾಲಯದ ಶ್ರೀ ಅಪ್ಪಣ್ಣಾಚಾರ್ಯ ಗುರುಗಳನ್ನು ಸಂಪರ್ಕಿಸಿ. ಗುರುಗಳು ಶ್ರೀ ರಾಘವೇಂದ್ರ ಗುರುಗಳ ಹಾಗೂ ಸಾಯಿಬಾಬಾ ಗುರುಗಳ ಭಕ್ತರು ಮತ್ತು ಅವರಿಗೆ ಜ್ಯೋತಿಷ್ಯ ಪರಂಪರೆಯ ಹಿನ್ನೆಲೆ ಇದೆ. ಸ್ಕ್ರೀನ್ ಮೇಲೆ ಕಾಣಿಸುತ್ತಿರುವ ನಂಬರ್ ಮೂಲಕ ನೀವು ನಿಮ್ಮ ಸಮಸ್ಯೆಯ ಪರಿಹಾರಕ್ಕಾಗಿ ಇವರನ್ನು ಸಂಪರ್ಕಿಸಬಹುದು. अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्री लक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः। अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। ॐ श्रीलक्ष्मीनारायणाय नमः।